वागर्थाविव सम्पृक्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। जगतः पितरौ वागर्थाविव सम्पृक्तौ पार्वती परमेश्वरौ प्रणम्य अद्यतन वर्गस्य आरम्भं कुर्मः। आदौ कालिदासस्य उक्तिमेकां दृष्ट्वा अग्रे विषयं प्रति गच्छामः। विकारहेतौ सति विक्रियन्ते येषां न चेतांसि त एव धीराः। ते एव धीराः के येषां चेतांसि विकारहेतौ सति न विक्रियन्ते ते एव धीराः। येषां मनः विकार निमित्तम अथवा विकार हेतु अस्ति यत्र तथापि मनसि परिवर्तनं न भवति। यस्मिन् कार्ये सन्ति ते कार्यकरणकाले विघ्नानि आगच्छन्ति, कष्टमागच्छति, तथापि कार्यं न परित्यजन्ति। ते एव धीराः। तेव स्थिररूपेण स्थित्वा कार्यं कुर्वन्ति। विकार हेतुः सति विकारार्थं कारणमस्ति। तत्र वातावरणं विकार निमित्तम् अनुकूलमस्ति, तथापि कार्ये ते निरन्तरं भवन्ति। कार्यकरणे तेषां क्लेशः न भवति। ते एव धीराः स्थितप्रज्ञाः इति भगवद्गीतायां भगवान् उक्तवान्। यद्यपि विभिन्न वातावरणं भवति, तथापि तेषां मनसि परिवर्तनं न भवति, चाञ्चल्यं न भवति। संस्कृतभारत्याः कार्यकर्तारः वयं। यद्यपि कोरोनाख्य रोग कारणेन वातावरणे परिवर्तनमस्ति, वातावरणम् उक्त्वा विपरीतं वातावरणमस्ति, अनुकूलं वातावरणं नास्ति इति उक्त्वा संस्कृतभारत्याः कार्यकर्तारः वृथा न उपविशन्ति, किन्तु ते निरन्तरं कार्यं कुर्वन्ति एव। अतः पठनं पाठनं सर्वविधकार्यम् इदानीं संस्कृतभारत्याः कार्यकर्तारः कुर्वन्तः सन्ति। ते धीराः सन्ति इति कालिदासः संस्कृतभारत्याः कार्यकर्तॄन् उद्दिश्य उक्तवान् स्यात्। अद्य उपमालङ्कार विषये, उपमा कालिदासस्य इति वचनस्य निरूपणार्थम् उदाहरणं स्वीकुर्मः, परिशीलनं कुर्मः। यदा शान्तं वातावरणमस्ति तदनुसृत्य कालिदासः उदाहरणं ददाति। पूर्वं वयं दृष्टवन्तः शान्तमयम् आश्रमं गतवान् दिलीपः सपत्नीकः। तत्र
अरुन्धत्या सह उपविशन् अस्ति। गुरुः वसिष्ठः अनुष्ठानं कुर्वन् अस्ति, तं पश्यति इति दृष्टवन्तः। स्वाह एव हविर्भुजम् इति अत्यन्तं पवित्रं वातावरणं, तदनुगुणम् उचितम् उदाहरणं दत्तवान् कालिदासः। इदानीं विपरीतम् अस्ति इति चिन्तयतु। वातावरणं शान्तमयं वातावरणं न, शोकमयं वातावरणम् अस्ति। तथापि वर्णनसन्दर्भे कालिदासः तदनुगुणम् उदाहरणं ददाति। इदानीं सन्दर्भः अस्ति कैकेयी रामस्य पट्टाभिषेकं स्थगयितुम् इच्छति। रामस्य स्थाने भरतस्य पट्टाभिषेकः भवेत् इति तस्याः इच्छा। यदि रामः नगरे एव भवति तदा क्लेशः भवति, अतः रामेण वनवासः कर्तव्यः इति मनसि तस्याः इच्छा। कथं रामस्य पट्टाभिषेकं स्थगयितुं शक्नोति? इदानीं सा स्मृतवती एकं विषयं। पूर्वं दशरथ महाराजेन एका प्रतिज्ञा कृता अस्ति। हे कैकेयी, भवती वरद्वयं पृच्छतु, अहं दास्यामि। कारणं भवती युद्धे मम साहाय्यं कृतवती इति पूर्वतन वृत्तान्तम् अनुसृत्य दशरथः वरद्वयं दास्यामि इति प्रतिज्ञां कृतवान् किल। तत् स्मृत्वा इदानीं सा वरद्वयं पृच्छति। किन्तु वरद्वय कारणेन कीदृशं फलं भवेत्? अनुकूलं फलं भवति वा अथवा प्रतिकूलं भवति वा इति चिन्तयामः। प्रतिकूलम् अस्ति। अतः तदनुगुणम् उदाहरणं ददाति कालिदासः। कैकेयी वरद्वयं पृष्टवती, तस्याः मुखतः यानि वाक्यानि आगतानि तानि वाक्यानि विषमयानि सन्ति। विषं किं करोति? मारयति किल, मारणशक्तिः अस्ति। तादृशं विषमयं वाक्यं तस्याः। अतः उदाहरणमपि कालिदासः तदनुगुणं ददाति। श्लोकं पश्यामः। सा किलाश्वासिता चण्डी भर्त्रा तत्संश्रुतौ वरौ उद्ववामेन्द्रसिक्ताभूः विलमग्नाविवोरगौ। सा किल आश्वासिता चण्डी भर्त्रा
तत्संश्रुतौ वरौ उद्ववाम इंद्रसिक्ता भूः बिलमग्नौ इव उरगौ। सा कैकेयी वरौ उद्ववाम पृष्ठवती इति अर्थः। सा वरौ वरद्वयं पृष्टवती। पूर्वमेव तस्याः आग्रहः अस्ति मनसि, रामस्य पट्टाभिषेकः मा भवेत्, मम पुत्रस्य एव पट्टाभिषेकः भवतु इति। तादृश आग्रहेण सा वदति, स्वकीय कोपभावं प्रकटयति दशरथ महाराजस्य पुरतः। तदा दशरथः तस्याः भर्ता आश्वासनं करोति, एवं कोपः मास्तु, एवं समाधानं करोति। किन्तु तथापि सा चण्डी कोपयुक्ता सा कैकेयी वरौ उद्ववाम, उद्गमयति स्म। कीदृशौ वरौ? पूर्वमेव दशरथेन दत्तौ वरौ, तत्संश्रुतौ वरौ। दशरथेन पूर्वमेव एकस्मिन् सन्दर्भे दत्तौ। सः अहं वरं दास्यामि इति प्रतिज्ञां दत्तवान् एव। तत् स्मारयित्वा पूर्वं मह्यं वरद्वयं दास्यामि इति उक्तवान् किल, इदानीं ददातु, वरद्वयम् अहं पृच्छामि, ददातु इति सा वरद्वयं पृच्छति। वरद्वयं कीदृशं? निश्चयेन तदनन्तरं दशरथस्य जीवनं गच्छति। वैधव्यफला भविष्यति सा। तथापि तस्याः अपि बाधा अस्ति, पत्युः अपि बाधा अस्ति। तथापि सा किं कृतवती? वरं पृष्टवती, वरद्वयं पृष्टवती। अतः वरद्वयमपि विषयुक्तम् अस्ति। अतः उदाहरणे कालिदासः किम् उक्तवान्? बिलमग्नौ उरगौ इव। उरगौ, उरगः नाम सर्पः इत्यर्थः। सर्पद्वयं, उरगौ सर्पद्वयं। सर्पद्वयं कुत्र अस्ति? बिलमग्नौ, बिले, वल्मीके अस्ति। भूः, भूमिः इंद्रसिक्ता भूमिः। अत्र इंद्र इति शब्दस्य अर्थः वृष्टिः इत्यर्थः। ग्रीष्मकाल अनन्तरं प्रप्रथमं वृष्टिः पतति। वृष्टिजलेन आर्द्रीभावं प्राप्नोति भूमिः, आर्द्रा सा। तदा बिले विद्यमान सर्पद्वयं पूर्वं ग्रीष्मकाले बहिः औष्ण्यम् इति कारणेन अन्तः
वसति बिले वसति सर्पद्वयम्। यदा प्रप्रथमं वृष्टिः आगच्छति तदा औष्ण्यम् अन्तः गच्छति। झटिति सर्पद्वयं बिलात् बहिः आगच्छति। इन्द्रसिक्ता भूः बिलमग्नौ उरगौ उद्ववाम। उरगौ इव उद्ववाम। यथा ग्रीष्मकालावसाने प्रप्रथम वृष्टिजलेन सिक्ता भूः भूमिः बिलमग्नौ उरगौ बिले विद्यमानं सर्पद्वयम् उद्ववाम उद्गमयति बहिरानयति। तथा कैकेयी कीदृशी सा? चंडी कोपयुक्ता। यद्यपि भर्त्रा आश्वासिता, भर्ता तस्याः समाधानं कृतवान्, तथापि कोपस्य समाधानं नास्ति। तस्या सा उद्गमयति, वरद्वयम् उद्गमयति नाम अपृच्छत्। तत् संश्रुतौ वरौ पूर्वं दशरथेन दत्तौ वरौ अपृच्छत्। अत्र वरौ उपमेयमस्ति, उपमानम् उरगौ इति। वरद्वारा निश्चयेन विपरीतं फलं भवति। एकं तु दशरथस्य मरणम्। तेन कारणेन वैधव्यफला भवति कैकेयी। राज्येपि संपूर्णं परिवर्तनं भवति। तादृश विषयुक्तं विपरीतजनकम् अस्ति वरद्वयम्। अतः विपरीतयुक्तम् इति निवेदयितुं सूचयितुं उरगस्य उदाहरणं ददाति। सा कुपिता अस्ति, चण्डी इति पदेन निवेदयति। भूमिः उष्णेन पीडिता अस्ति, कैकेयी कोपेन पीडिता अस्ति। यथा प्रप्रथमं जलं पतति, वृष्टिजलं पतति, अत्र एक सन्तोषवार्तां शृणोति, किन्तु सन्तोषं न ददाति तस्याः। पट्टाभिषेकम् इति वार्तां शृणोति। तदा रामस्य पट्टाभिषेकः वा, तर्हि मम पुत्रस्य का गतिः? एवं चिन्त्य तदा वरद्वयरूपेण पृच्छति। अतः तस्याः कोपः चण्डी इति उक्तवान्। कैकेय्याः विशेषणं पदम्। अत्र भूमिः इन्द्रसिक्ता इति अस्ति। अतः वर्षाकालात् पूर्वम् अस्ति ग्रीष्मकालः। ग्रीष्मकाले अत्यन्त उष्णमस्ति। औष्ण्येन उष्ण सहितम् अस्ति भूमिः।
औष्ण्य पीडिता अस्ति भूमिः तत्र कोपपीडिता अस्ति कैकेयी सा वरौ उद्ववाम वरद्वयं पृष्ठवती तस्याः मुखतः बहिरागच्छति वाक्यद्वयेन वरम् आगच्छति अत्र बिलं नाम अत्र मुखं मुखात् आगच्छति अतः अत्र उपमाने बिलात् सर्पद्वयम् आगच्छति उरगौ उरः नाम वक्षस्थलम् इत्यर्थः उरसा गच्छति इति कारणेन उरगः सर्पः सर्पद्वयं बिलात् आगच्छति एवं तस्याः मुखात् वरद्वयम् आगच्छति अत्यंत विषयुक्त सर्पद्वयं विषयुक्तं सर्पद्वयं तत्र वरद्वयमपि अत्यंत विपरीतजनकं वरद्वयम् अतः यत्र शोकस्य विषयः अस्ति दुःखस्य विषयः अस्ति विषयं दृष्ट्वा तस्य फलं किं भवति इति ज्ञात्वा तदनुगुणम् उदाहरणं ददाति कालिदासः अत्र उद्ववामेन्द्रसिक्ता भूः बिलमग्नौ उरगौ इव उद्ववाम भर्त्रा आश्वासिता चण्डी सा कैकेयी तत्संश्रुतौ वरौ उद्ववाम एवं अत्र कालिदासः उपमालङ्कारस्य प्रयोगं सम्यक् कृतवान् अस्ति अग्रे अपि यदा वर्णयति तत्रापि उपमालङ्कारस्य प्रयोगं करोति कैकेय्याः विपरीतचिन्तनेन अथवा तस्याः इच्छा मम पुत्रः महाराजः भवेत् इति किन्तु सः अङ्गीकरोति वा न वा तस्य इच्छा अस्ति वा न वा तस्याः चिन्तनमेव नास्ति किन्तु सा पृष्टवती प्रथमवरेण रामस्य वनवासः द्वितीयवरेण पुत्रस्य सिंहासनप्राप्तिः पट्टाभिषेकः दशरथस्य वाक्यपरिपालनार्थं प्रस्थितवान् वनं प्रति रामः यदा भरतः आगच्छति वार्तां ज्ञात्वा अत्यन्त दुःखितः अहं राज्यं न स्वीकरोमि राज्यस्य परिपालनं कर्तुम् अर्हः रामः एव मम ज्येष्ठः श्रीरामः एव अतः अहं न स्वीकरोमि पुनः अहं रामस्य पुरतः प्रार्थनां करोमि भवान् आगच्छतु नगरम् आगच्छतु देशस्य संरक्षणं करोतु इति अहं प्रार्थनां करोमि इति विचिन्त्य तद् कार्यमेव यः दोषः मात्रा कृतः कैकेय्या कृतः तस्य दोषस्य परिहारः इति चिन्तितवान् एकं तु रामस्य विषये तस्य अत्यन्त प्रीतिः भक्तिः दृढभक्तिरिति ज्येष्ठे राज्यतृष्णापराङ्मुखः
यदा श्रीरामः अस्ति मम ज्येष्ठः भ्राता अस्ति तदा सः एव भवेत् राजा, अहं न इति राज्यविषये तस्य पराङ्मुखः, तस्य अनिच्छा इच्छा नास्त्येव। द्वितीयं मातुः पापस्य भरतः प्रायश्चित्तमिवाकरोत्। तस्य कार्यं कीदृशमासीत्? यः दोषः मात्रा कृतः तस्य दोषस्य पापस्य परिहाररूपेण आसीत्। कथं परिहारं कृतवान्? इदानीं साक्षात् वनं गच्छति, रामस्य मेलनार्थं गच्छति, रामं मिलति, प्रार्थनां करोति, हे राम, हे अग्रज, भवान् पुनः आगच्छतु, राज्यपरिपालनं करोतु, अहं न इच्छामि, भवता एव करणीयमस्ति राज्यपरिपालनम् इति पौनःपुण्येन प्रार्थनां करोति। किन्तु रामः कीदृशः? रामो दुर्नाभिभाषते। एकवारम् एकं वाक्यं वदति चेत् तस्य वाक्यस्य परिवर्तनं न करोति। पूर्वमेव सः पितुः पुरतः वाग्दानं दत्तवान्, अहं वनवासं करोमि इति। अतः प्रत्यागमन साध्यं न, अतः सः निराकृतवान्। हे भरत, एतत् साध्यं न, अहं पितृवाक्य परिपालनं कर्तुम् इच्छामि, पिता एव उक्तवान् भवान् वनवासं करोतु इति, तस्य वाक्यस्य उल्लङ्घनं न करोमि, अतः अहं वनवासं करोम्येव इति अग्रहेण उक्तवान्। इदानीं पुनः सः भरतः एका विज्ञापनाम् एकां करोति, पादुकाद्वयं ददातु, पादुकां सिंहासने स्थापयित्वा राज्यपरिपालनम् अहं करोमि, यावत्पर्यन्तं भवान् वनवासं करोति तावत्पर्यन्तम् अहं राज्यपरिपालनम् अहं करोमि। अहं करोमि इति न, भवतः पादुकां संस्थाप्य अहं राज्य संरक्षणं करोमि, यदा पुनः भवान् आगच्छति अहं राज्यं प्रत्यर्पयामि इति तदेव वर्णयति कालिदासः। तम् अशक्यम् अपाकृष्टुं निदेशात् स्वर्गिनः पितुः, ययाचे पादुके पश्चात् कर्तुं राज्याधिदेवते। राज्यस्य अधिदेवता रूपेण पादुकां संस्थाप्य अहं संरक्षणं करोमि, यदा पुनः आगच्छति अहं दास्यामि। तदेव यदा प्रार्थनां कृतवान् रामः अपि अङ्गीकृतवान्, अस्तु पादुकां दास्यामि इति उक्त्वा अस्तु भवान् गच्छतु। स विसृष्टः तथेत्युक्त्वा भ्रात्रा नैवाविशत्पुरीं। यदा पादुकाद्वयं प्राप्तवान् पुनः अयोध्यां न गतवान्, पूर्वमेव नन्दिग्रामे स्थित्वा शासनं कृतवान्। नन्दिग्रामगतस्तस्य राज्यं न्यासमिवाभुनक्। अत्र भरतस्य वैशिष्ट्यं प्रदर्शयति उदाहरणद्वारा कालिदासः। भवान् एकं तु रामस्य पादुका एव इदानीं राजा अस्ति, पादुकायाः आज्ञया अहं कार्यं करोमि, पादुकायाः सेवकोऽहं कार्यं करोमि। एतत् निरन्तरं न, तात्कालिकं। यावत्पर्यन्तं
रामः वने अस्ति, वनवासं करोति, तावत्पर्यन्तमेव। यदा पुनः प्रत्यायाति तदा अहं पुनः प्रत्यर्पयामि। तदेव न्यासम् इव। न्यासम् इव सामान्यम् इदानीम् अस्माकं व्यवहारे अस्ति। स्वर्णम् अथवा मुख्यवस्तूनि सन्ति, अमूल्यवस्तूनि सन्ति। चोरभयात् वयं गृहे न स्थापयामः। वित्तकोशे एतदर्थं पृथक् व्यवस्था अस्ति, लॉकर् सिस्टम् इति वदामः, तत्र वयं स्थापयामः किल। एकवारं स्थापयति चेत् वित्तकोशः अस्माकं वस्तूनि स्वीकरोति वा? न, सुरक्षितरूपेण स्थापयति, वस्तूनां रक्षणं करोति। यदा पुनः आवश्यकं पुनः आगत्य स्वीकर्तुं शक्नुमः। डेपोसिट् इति एव वदामः किल, डेपोसिट् कुर्मः तत्र लॉकर् मध्ये वयं स्थापयामः वस्तु। एवमेव राज्यं दत्तमस्ति, तद् राज्यस्य संरक्षणं कृत्वा पुनः यदा रामः आगच्छति अहं प्रत्यर्पयामि। तदेव न्यासम् इति। यद् वस्तु अस्माकं समीपे दत्तं नाम दानुरूपेण दत्तं न, समर्पितम् अर्पितम् अस्ति, जागरूकतया सुरक्षिततया स्थापयतु, यदा पुनः अहम् आगच्छामि भवतः सकाशात् स्वीकरोमि इति अस्ति किल। तादृशमनोभावेन एतत् राज्यं मम राज्यं न, साक्षात् श्रीरामस्य मम ज्येष्ठस्य राज्यमस्ति। तात्कालिकरूपेण अहं तत् कार्यं करोमि, शासनकार्यं करोमि, वस्तु संरक्षणम् अहं करोमि। राज्यम् एक वस्तु अस्ति, तस्य संरक्षणम् अहं करोमि। यदा रामः आगच्छति पुनः प्रत्यर्पयामि। तदेव न्यासम् इव अभुनक्। एवम् एकं तु वरविषये उक्तवान्, अत्यन्त कठोरः विषयः, वैपरीत्यं जनयति। किन्तु अत्र भरतस्य दृढप्रतिज्ञा अस्ति। रामस्य उपरि तस्य प्रीतिः भक्तिः, अनन्तरं धर्मविषये तस्य आसक्तिः। तेन कारणेन न्यासमिव अभुनक्, राज्यं न्यासम् इव अभुनक्। राज्यं मह्यं दत्तमिति न, संरक्षणार्थं किञ्चित् कालं भवान् स्थापयतु, यदा पुनः अहम् आगच्छामि मह्यं ददातु। रामः एवं न उक्तवान्, किन्तु भरतस्य मनसि तादृशभावः, एतत् मम राज्यं न, रामस्य राज्यं। रामस्य प्रतिनिधिः अस्ति अत्र पादुका, पादुकायाः सेवकः अस्मि अहं। यदा रामः आगच्छति अहं सम्पूर्णं प्रत्यर्पयामि। कीदृश गुणः तस्य, कीदृशी भक्तिः रामस्य उपरि भरतस्य। अतः तादृशानां चरित्रं दृष्ट्वा एव चापलाय प्रचोदितः इति पूर्वं कालिदासः उक्तवान् किल। कीदृश भ्रातरः, तेषां गुणाः कीदृशाः, अद्भुत गुणयुक्ताः। एवम् एकत्र कैकेय्याः वरविषये उक्तवान्, किन्तु भरतस्य विषयेपि एवं तस्य गुणं प्रदर्शितवान् अस्ति। इदानीम् अन्यमेकम् उदाहरणं स्वीकुर्मः। यथा कैकेयी वरं पृष्टवती यदि दृष्टवन्तः, इदानीम् अन्या एका अस्ति शूर्पणखा। शूर्पणखायाः विषये यदा वर्णयति
तथापि सा तु विषयुक्ता किल, अतः तदनुगुणम् उदाहरणं ददाति कालिदासः। रावणावरजा तत्र राघवं मदनातुरा अभिपेदे निदाघार्ता व्याळीव मलयद्रुमम्। सा शूर्पणखा राघवम् अभिपेदे उपागच्छति प्राप्नोति। सा शूर्पणखा कीदृशी? सा का रावणावरजा, रावणस्य अनुजा। कीदृशी अस्ति सा? मदनातुरा, मदनज्वर पीडिता अस्ति, काममोहिता अस्ति। अत्यन्तं सुन्दरं रामं दृष्ट्वा कामवशात् तस्य पुरतः गच्छति, प्रार्थनां करोति, मां विवाहं करोतु इति। अतः रामं प्रति गच्छति। तस्याः कामस्य शमनं कर्तुं रामस्य समीपं गच्छति, रामं प्रति गच्छति। अत्र उदाहरणे कालिदासः वदति व्याळी इति। व्याळी नाम स्त्री सर्पः इत्यर्थः। यथा व्याळी किं करोति? अभिपेदे उपागच्छति। कुत्र उपागच्छति? मलयद्रुमम्, चन्दनतरुः, चन्दनतरुं व्याळी उपागच्छति। कदा? निदाघार्ता व्याळी, अत्यंत ग्रीष्म उष्णेन पीडिता अस्ति। स्त्रीसर्पः व्याळी पीडिता अस्ति। सा उष्णप्रशमनं कर्तुं, उष्णशमनार्थं किं करोति? शीतलवस्तु यदस्ति तत्र गच्छति। चन्दनवृक्षः अत्यन्त शीतलवृक्षः अस्ति, अतः शीतलवृक्षं प्रति गच्छति, शीतलवृक्षं प्राप्नोति। एवं मदनातुरा अस्ति, काममोहिता अस्ति, कामज्वरपीडिता अस्ति शूर्पणखा। तस्याः ज्वरशमनार्थं, कामज्वर निवारणार्थं शीतलं नाम अत्र सुन्दरं श्रीरामं राघवम् अभिपेदे प्राप्तवती, तं प्रति गतवती स्म। अतः राघवः अस्ति, राघवम् उपमेयम् अस्ति। अत्र उपमानं मलयद्रुमं चन्दनवृक्षम्। का प्राप्नोति? सा शूर्पणखा कीदृशी? मदनातुरा, मदनातुरा शूर्पणखा रामम् अधिपेदे प्राप्तवती, रामं प्रति गतवती, उपागच्छत्।
अत्र उपमाने मलयद्रुमं का मलयद्रुमं प्राप्नोति व्याळी कीदृशी निदाघार्ता निदाघार्ता व्याळी मलयद्रुमं प्राप्नोति यथा निदाघार्था व्याळी मलयद्रुमं प्राप्नोति तथा मदनातुरा शूर्पणखा राघवं प्राप्नोति। रामः सद्गुणसम्पन्नः अस्ति, प्रियदर्शनः अस्ति, अतः तं दृष्ट्वा काममोहिता सा तस्य समीपं गत्वा मां विवाहं करोतु इति। अतः यद्यपि सुंदरी रूपेण गच्छति किन्तु स्वभावः कीदृशः घोररूपा सा क्रूर गुणयुक्ता सा। तेन कारणेन एव कालिदासः व्याळी इति पदेन तस्याः गुणम् उक्तवान् अस्ति। अग्रेपि यदा राघवः रामः निराकरोति न मम पत्नी अत्रैव अस्ति, अहं विवाहितः अस्मि, इदानीं मम अनुजः अस्ति, यदि आवश्यकं तं पृच्छतु इति लक्ष्मणं प्रति प्रेषयति। लक्ष्मणस्य समीपं गत्वा सा पृच्छति। तदा लक्ष्मणः वदति प्रथमं मम समीपं न आगतवती, ज्येष्ठमेव तिष्ठवती किल, पुनः तत्रैव गच्छतु इति रामः लक्ष्मणं प्रति प्रेषयति, लक्ष्मणः पुनः रामं प्रति प्रेषयति। इतस्ततः सा अटति। तत् कथम् उदाहरणेन कालिदासः वदति नदी इव उभयकूलभाक् इति। यदा नदी तीरद्वय स्पर्शनमपि करोति, एकत्र गच्छति पुनः वेगेन पुनः अन्यतीरं गच्छति पुनः अन्यतीरम् आगच्छति, एवं एकस्मात् तीरात् अन्यतीरम् अन्यस्थानतः पुनः अन्यं तीरम्, एवं पुनः पुनः इतस्ततः यथा अटति नदी एवं सा शूर्पणखा रामात् लक्ष्मणं पुनः लक्ष्मणात् रामम् इति इतस्ततः अटति। अतः रामः अपि नाङ्गीकरोति, लक्ष्मणः अपि नाङ्गीकरोति। एवं सुन्दर उदाहरणेन उदाहरण औचित्येन अस्मान् सर्वान् आनन्दयति कालिदासः। तस्य ग्रन्थस्य पठनेन अत्यन्तम् अनिर्वचनीयम् आनन्दं वयम् अनुभवामः एव। यद्यपि द्वित्रान् पञ्चशान् श्लोकान् वयं पठामः, तथापि अस्माकं मनसि सन्तोषः अस्ति। यदि कालिदासस्य सर्वान् ग्रन्थान् पठामः किं वा वक्तव्यम्, अस्माकम् आनन्दस्य सीमा एव न भवति। तादृशम् आनन्दं वयम् अनुभोक्तुं शक्नुमः एव। वाग्देव्याः अनुग्रहेण तादृशः अवसरः भवेत् इति प्रार्थनया वयम् अद्यतनवर्गस्य समापनं कुर्मः। पुनः दर्शनपर्यन्तं मदीयनमस्कारान् निवेद्य वदतु संस्कृतं, जयतु भारतं। नमस्कारः।